अभ्यासेन तु कौन्तेय संस्कृताध्ययनस्य आरम्भादेव उच्चारणशुद्धता लिपिज्ञानञ्च भवतु इति मम वचनं शृण्वन्ति वा इति शङ्कमाना एव छात्रान् वर्गेषु स्मारयामि। तेषु अन्यतमा श्रीदेवी। सा काचित् योगशिक्षिका या ज्योतिषम् आयुर्वेदः भगवद्गीता भक्तिगीतानि च इति भिन्नविषयाणाम् अध्ययने अध्यापने च रता अस्ति। सा संस्कृतच्छात्रा आरम्भे एव शिष्टमार्गम् अवलम्बताम् इति मत्या अहम् उच्चारणं प्रधानम् अस्ति, तस्य सिद्ध्यर्थं देवनागरी लिपिज्ञानम् अनिवार्यम्, अत्र प्रयत्नः करणीयः इति स्पष्टम् अवदम्। एषा श्रीदेवी तु श्रद्धालुः। मम वचनं दृढं मनसि निधाय अभ्यस्य च स्वकौशलं वर्धितवती। भगवन्नामलेखनेन तृप्तिं प्राप्तवती सा लेखनं ध्यानाय कल्पते इति अन्वभवत्। गतशरदि आयुर्वेदचिकित्सायै भारतं गतवती सा। तत्रत्य नियमानुसारं चिकित्सेतरविषयाः बाह्याः बहिः एव स्थापनीयाः। अतः दूरवाणी सङ्गणकादिप्रयोगः वृथा जल्पनम् इत्यादिकम् अकार्यम्। तदा श्रीदेवी लेखनेन ध्यानं स्वाध्यायञ्च कर्तुं सङ्कल्पितवती। 6 सप्ताहाः तत्र यापिताः प्रायः। तस्मिन् काले सा भगवद्गीतायाः आदिमान् 4 अध्यायान् लिखितवती, यत्र 200 श्लोकाः स्युः। लेखने अभिमानं वहन्त्या तया अहं सूचिता लेखनसमये प्रतिक्षणं सध्यानं लिखितम् इति। आश्चर्यास्पदम् एतत् अपि। तत्रत्य परिचारिका काचित् लिखितानि पुटानि दृष्ट्वा तानि मुद्रितानि इति भ्रामिता अभवत्। एतत् श्रुतवत्या मया कश्चित् विशिष्टः आनन्दः अनुभूतः। अस्याः लेखनसाधना उच्चारणसामर्थ्यवर्धनेच्छुभ्यः छात्रेभ्यः प्रेरणादायिनी भवेत्। जयतु लेखनकौशलं, जयतु उच्चारणनैपुण्यम्।